अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। संसदः प्राविड् सत्रस्य अद्यास्ति द्वितीयं दिनं। गोवा विधानसभायाम् अनुसूचितजनजातिवर्गाय आरक्षणप्रदातृविधेयके लोकसभायां भवेत् चर्चा। राज्यसभायां सामुद्रिकवस्तुपरिवहनविधेयकस्य अभ्युपगमनस्य अस्ति सम्भावना। उपराष्ट्रपतिना जगदीप धनखड़-वर्येण लिखितं पदात्यागपत्रम्। राष्ट्रपतिपदासीनां प्रति लिखिते पत्रे स्वास्थ्यकारणानि कारणत्वेन उपस्थापितानि। 27-2000 ऑगस्ट मासं यावत् विनिर्धारितः आसीत् तदीयः कार्यकालः। बिहारराज्ये मतदातृसूचेः पुनरीक्षणप्रक्रियायाः पक्षे निर्वाचनायोगेन शीर्षन्यायालये स्वीयकथनम् उपस्थापितम्। आयोगेन कथितम् आधार मतदातृ खाद्यान्न सुविधापत्रैः कस्यचिदपि भारतीयनागरिकता न भवति प्रमाणिता। बांग्लादेशस्य वायुसेनायाः F-7 प्रशिक्षक विमानदुर्घटनायां विमानचालकं समेत्य 20 जनानाम् अभवत् मृत्युः। 70+ जनाः व्रणिताः। दुर्घटनाकारणानाम् अन्वीक्षणं कर्तुं प्रशासनेन कृतः आदेशः। एकदिवसीयः राजकीयशोकः अस्ति तत्र उद्घोषितः। शत्रुञ्जयक्रीडायाः महिला विश्वचषकप्रतियोगितायाम् उपान्त्यचक्रं प्राप्नोत् भारतस्य क्रीडिका दिव्या देशमुख इत्येषा। प्रागुपान्त्यचक्रे स्वदेशीयाम् एव जी हरिका इति नामधेयां क्रीडिकां पराजितवती असौ। अथ वार्ताः विस्तरेण। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य राष्ट्रपतिभवने भारत स्काउट्स गाइड्स इत्येतस्याः संस्थायाः स्काउट्स गाइड्स रोवर्स रेंजर्स इत्येतान् प्रमाणपत्राणि प्रदद्यात्। अवधानयोग्यं यत् भारत स्काउट्स गाइड्स इत्येतत् देशस्य सर्वतः बृहत् स्वैच्छिकम् अराजनीतिकं निर्धारितपरिधानयुतं युवसङ्घटनम् अथ शैक्षिकान्दोलनमस्ति। एतत् सङ्घटनं भेदभावं विना युवकयुवतीनां चरित्रनिर्माणार्थम् अनारतं कार्यं करोति। नैतिकमूल्यानां सिद्धान्तानां संवर्धनक्रमे एतस्य सङ्घटनस्य महत्त्वपूर्णभूमिका अस्ति। द भारत स्काउट्स एण्ड गाइड्स इत्येतत् हि भारते विद्यमानं राष्ट्रियं सङ्घटनमस्ति। संसदः प्राविड् सत्रस्य अद्य द्वितीयं दिनमस्ति। लोकसभायाः अथ राज्यसभायाः कार्यसूच्याम् अद्य नैकानि विचारयोग्यानि विधेयकानि सूचीबद्धानि सन्ति। ध्यातव्यं यत् लोकसभायाम् अद्य गोवा राज्यस्य विधानसभाक्षेत्रेषु अनुसूचितजनजातीनां प्रतिनिधित्वस्य 24-2000 पुनर्समायोजनविधेयकं चर्चार्थं प्रस्तोष्यते। एतत् विधेयकं केन्द्रीयमन्त्री अर्जुनराममेघवालः प्रस्तोष्यति। अपरत्र राज्यसभायाम् अद्य ऐषमः समुद्रद्वारा वस्तुपरिवहनविधेयकं चर्चार्थं संस्तुत्यर्थं च प्रस्तोष्यते इति। तत्रैव सत्रस्य प्रथमे दिने लोकसभायाः कार्याचरणं दिवङ्गतेभ्यः पूर्वसांसदेभ्यः श्रद्धाञ्जलिं समर्प्य समारब्धमासीत्। प्रश्नकाले विपक्षेण कृतेन कोलाहलेन सदनस्य कार्याचरणं बाधितं जातम्। अत्र अवधौ लोकसभाध्यक्षः प्रश्नकालस्य अनन्तरं विपक्षेण आग्रहं कृतवान् यत् ते स्वविषयान् एव सदने उपस्थापयन्तु, परञ्च तत्र कोलाहलः अभवत् एव। अनेन एव कारणेन लोकसभायाः कार्याचरणं मध्याह्ने 12 यावत् तदनु 2 यावत् स्थगितं जातमासीत्। विपक्षेण कृतं कोलाहलं समीक्ष्य सदनं सायं 4 पुनश्च आदिनं यावत् स्थगितम् अभवत्। एतस्मिन् क्रमे भाजपासांसदः वैजयन्त जयपाण्डा इत्येषः ऐषमः आयकरविधेयके निर्मितसमित्यै प्रतिवेदनं समर्पितवान्। 5 मासेषु एव एषा समितिः 36 संख्याकानि उपवेशनानि आयोज्य निर्धारितसमयसीमायाः आभ्यन्तरे एव प्रतिवेदनानि समर्पितवती इति।
जगदीप धनखडवर्यः स्वकीय उपराष्ट्रपतिपदात् त्यागपत्रं विलिखितवान्। असौ स्वकं त्यागपत्रं राष्ट्रपतिपदासीनायै द्रौपदी मुर्मुवर्यायै अयच्छत्। अनेन लिखिते पत्रे स्वास्थ्यकारणानि तत्र कारणत्वेन उपस्थापितानि। पत्रे असौ प्रधानमन्त्रिणं सम्मानितं मन्त्रिपरिषदं प्रति कृतज्ञताम् अपि अभिव्यक्तवान्। विदेशवस्त्रमन्त्रालयोः राज्यमन्त्री पबित्रा मार्गरेटा इत्येषः एस्वातिनी अथ लेसोथो इत्यनयोः देशयोः आधिकारिकयात्रायाम् अस्ति। एतस्मिन् यात्रावधौ असौ लेसोथो देशस्य श्रमवृत्तिमन्त्रिणा सेलिनो मोखोसी इत्यनेन सह मेलनं विहितवान्। अथ भारत लेसोथो देशयोः द्विपक्षीयसम्बन्धेषु सविस्तरं चर्चितवान्। पबित्रा मार्गरेटा इत्यसौ लेसोथो देशस्य शिक्षाप्रशिक्षणमन्त्रिणं एंटोई रापापा इत्येतम् अपि अमिलत्। अनेन सहैव पबित्रा मार्गरेटा श्वः प्रभृति अर्थात् 23 दिनाङ्कात् 25 दिनाङ्कं यावत् दक्षिणाफ्रीकायाः यात्राम् अपि कुर्यात्। केन्द्रीयमन्त्री धर्मेन्द्रप्रधानः लोकसभायां नेतृप्रतिपक्षस्य राहुलगान्धेः अथ कांग्रेस सांसदस्य प्रियंका गान्धेः च संसदीयम् आचरणम् आलोचितवान्। संसदः प्रावृट्सत्रस्य प्रथमे दिवसे असौ आक्षिप्तवान् यत् कांग्रेस सांसदाः विशेषरूपेण राहुलगान्धिः प्रियंका गान्धिः च संसदः कार्याचरणे बाधां जनयन्ति। केन्द्रीयमन्त्रिणा अग्रे कथितं यत् संसद्भवनं कांग्रेस दलीयानां नैजः उपवेशनकक्षः नास्ति यत्र ते यदा कदापि अनुचितभाषायाः प्रयोगं कर्तुं शक्नुवन्ति। असौ कथितवान् यत् राहुलगान्धिः प्रियंका गान्धिः च चर्चाक्रमे सर्वदा पलायनं कुरुतः इति। राहुल गांधी जी और प्रियंका गांधी जी की निजी ड्राइंग रूम नहीं है। जब चाहे जिसको चाहे जिस प्रकार की भाषा से बात तो कर सकते हैं। ये भारत की संसद है, विधि व्यवस्था के तहत सभी को रहना पड़ेगा। वो भी चर्चा करे, चर्चा से खुद भाग रहे हैं क्योंकि उनको ज्यादा रुचि है पाकिस्तान की परस्त करना, ज्यादा उनकी रुचि है भारत की विपक्ष वाले ताकत को मदद करना। इसीलिए वो जवाबदेही तरीके से संसद में बोलना नहीं चाहते, बोल ही नहीं सकते हैं। नागर विमानन मंत्री राममोहन नायडू इत्येषः राज्यसभायां प्रश्नस्य प्रत्युत्तरे संसूचितवान् यत् ड्रीमलाइनर 87,700 इत्याख्यया विमानदुर्घटनया सम्बद्धं निरीक्षणं साम्प्रतमपि प्रचलति। असौ कथितवान् यत् सर्वविधनिरीक्षणस्य अनन्तरमेव एतत् प्रकरणं सदने उपस्थापयिष्यते। तदनु निरीक्षणाधारे एव देशे सुरक्षामानकाः इतोपि प्रभाविनः निर्मास्यन्ते। तावत् राज्यसभायां नागर विमानन मंत्री इदमपि कथितवान् यत् अहमदाबाद विमानदुर्घटनायाः अनन्तरं प्रशासनेन गृहसचिवस्य अध्यक्षतायां सुरक्षासम्बद्धा उच्चस्तरीया समितिः निर्मिता। इयं समितिः न केवलं भारतस्य अपि तु विश्वस्य सर्वेषु देशेषु विमानसम्बद्धानां सुरक्षामानकानाम् अध्ययनं करोति। अथ 3 मासेषु एव प्रतिवेदनं समर्पयिष्यति इति। न्यायमूर्तिः यशवंत वर्मा अधुना संकटापन्नः अस्ति। न्यायमूर्तिं यशवंत वर्मा पदच्युतं कर्तुं सांसदैः लोकसभाध्यक्षाय ओम बिरला इत्येतस्मै ज्ञापनं प्रदत्तं। यशवंत वर्मा विरुध्य 45,अधिकैकशतसंख्याकाः लोकसभासदस्याः महाभियोगप्रस्तावे हस्ताक्षराणि कृतवन्तः। संविधानस्य 3 अनुच्छेदानाम् अन्तर्गतं भाजपेति दलस्य सांसदः अनुराग ठाकुरः, भाजपेति दलसदस्यः रविशंकरप्रसादः, कांग्रेस नेता राहुल गान्धी, एनसीपी दलप्रमुखा संसत्सदस्या च सुप्रिया सुले इत्येषा नैके च 45,अधिकैकशतसंख्याकाः लोकसभासदस्याः प्रदत्तप्रस्तावे हस्ताक्षराणि कृतवन्तः। ध्येयं यत् न्यायमूर्तेः यशवन्तवर्मणः दिल्लीस्थिते प्राशासनिके आवासे 500 रूप्यकाणां मुद्रापत्राणि अर्धदग्धानि मिलितानि आसन्। व्यापके विस्तृते च संस्कृतक्षेत्रे नाटकादीनाम् अस्ति विशिष्टमाहात्म्यं। तत्रापि संस्कृतेन सह पालिप्राकृतादिभाषाणां च प्रयोगविज्ञानं विशिष्टं करोति। आधुनिके काले पालिप्राकृतादिभाषाभिः सह स्थानीयभाषाणां प्रयोगः अपि नाटकेषु बहुधा दृश्यते। ऐषमः विश्वसंस्कृतसम्मेलनावसरे अपि एतादृशस्य विविधभाषासंवलितस्य रूपकस्य प्रस्तुतिः अभवत्। तत्रैव अस्माकं वार्ताहरेण नारायणदत्तमिश्रेण नाट्यप्रस्तोत्रा डॉक्टर
प्रसाद भिडेवर्येण सह साधितं संवादांशम् अत्र अवलोकयामः। संस्कृतनाट्यग्रन्थानां बहुभाषीयं तत्र प्रसारणं न तत्र अधिकं नवीनं वस्तुतः बहु प्राचीनम् एतत् नाट्यशास्त्रादिषु अपि अत्र एतस्मिन् विषये बहु किमपि तथा उल्लिखितं तथा प्रयोगपथे अपि आनीतम् अस्ति। एतस्मिन्नेव क्रमे विश्वसंस्कृतसम्मेलनस्य अनुषङ्गेण मृच्छकटिकम् इत्यस्य प्रकरणग्रन्थस्य अपि बहुभाषीयं तत्र प्रदर्शनमत्र जातं। तस्यैव निर्देशकः अथ तत्र सूत्रधाररूपम् अपि यः अत्र निभालितवान् सः अपि अत्र उपस्थितः अस्ति। सः वर्तते अत्र उपस्थितः डॉक्टर प्रसाद भिडेवर्यः। तेन सहैव संवादं विधाय जानीमः यत् अत्र नाम एतस्य नाटकस्य किं वैशिष्ट्यमासीत् इति। अस्माभिः मृच्छकटिक इति रूपकस्य एका नूतना रङ्गावृत्ति प्रस्तुतः। तर्हि अद्यतनीयकाले मञ्चनयोग्या एषा रङ्गावृत्तिः वर्तते। अत्रस्थः सूत्रधारः आधुनिकः सूत्रधारः अस्ति। मूलपाठे अपि विविधभाषाणां प्रयोगः दृश्यते संस्कृतभाषया सह। अस्माभिरपि यत्र यत्र मूलपाठे प्राकृतमस्ति तत्र तत्र आधुनिकभारतीयभाषाणां प्रयोगः कृतः अस्ति। अहमपि अधुना किञ्चित् प्राकृतम् अनुसरामि येन जनाः अवगच्छन्ति सर्वं। प्राकृतं नाम आधुनिकं हिंदी भाषया अधुना अहम वदामि किंचित। तो इस नाटक में जो सूत्रधार है, ये सूत्रधार प्रवेशकों के माध्यम से नाटक की कहानी आगे आगे कहता जाता है और आज के जो संदर्भ है, समसामयिक संदर्भ, वो भी बीच बीच में देता है एक कमेंट्री की तरह, भाष्य की तरह। उससे इस नाट्य कथा का औचित्य क्या है आज ये लोगों को पता चलता है। वस्तुतः भवता बहुवारं नाम एवं विधं नाटकक्रमं प्रदर्श्य तत्र प्रशंसा लब्धा स्यात्। तत्र क्वचित् तत्र समालोचना अपि भवेत् मन्ये, यतोहि संस्कृतज्ञाः तथा कथयेयुः यत् हिन्दीभाषायाः प्रयोगमध्ये कथं जायते इति। वस्तुतः रीतिः अस्ति पूर्वतः नाम प्राक्तनी रीतिः परम्परा, परन्तु एवं नाम स्थितिः यदा भवति तदा किञ्चित् अनुभवविशेषः लब्धः वा? सर्वदा एवं भवति। अस्मिन् रूपके मूलतः सप्तभाषाणां प्रयोगः दृश्यते। संस्कृतेन सह तदा विद्यमानाः याः भाषाः आसन्, यथा प्राच्या, आवन्ती इत्यादीनां भिन्नानां प्राकृतानां प्रयोगः तत्र दृश्यते। प्रायः जनाः वदन्ति एतत्तु संस्कृतरूपकं, संस्कृतेन एव नाटनीयं, परन्तु मूलपाठे अपि केवलं त्रीणि एव पात्राणि संस्कृतभाषाया वदन्ति, अन्यानि सर्वाणि पात्राणि प्राकृतेन वदन्ति। और हमने आधुनिक रूप में भी जब इसको लाया तो इसका कारण ये है मूलतः संस्कृत के साथ हिंदी और अन्य भाषाओं का प्रयोग करने का, ताकि ये सामान्य लोगों तक पहुँचे। भवता तु रोचकरीत्या सूत्रधारस्वरूपं नाम अभिनीतं, किमपि तत्र प्रस्तोतुमर्हति सूक्ष्म लघ्वंशम्? ओहो हो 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 कृतं संगीतकम् अलम अनेन परिषत् कुतूहल विमर्दकारिणा चिरसंगीतोपासनेन अनेन संगीतोपासनेन क्षुधा मां बाधते मम अक्षिणी खटखटायते अतः गृहं गत्वा गृहिणीम् आहूय पृच्छामि अस्ति वा किंचित् प्रातराशो न वा इति। बहु सम्यक्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।